श्री शिव गौरी स्तोत्र। ओम श्री गणेशाय नमः। श्रीनिपाशपुष्पशरपुण्ड्रचापके करपङ्कजः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रीनिपाशपाणये उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अंचत पंचशिखोच्चमञ्च निकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं माला पुष्पश्रेणी गुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरां लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्रां रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमस्वं सुखमारूढवती सुवर्णवर्णां विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोव्यात् अरुणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानेः अनुरक्तकरां नवेन्दुचूडां अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीतिं करं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवलकलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिविडितं कचे जयति जीवितं शाम्भवं दत्तात्रेयं शिवं शान्तं इन्द्रनीलनिभं प्रभुं आत्ममायारतं देवं अवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुरबाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वं गुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्रीनिपाशपुष्पशरपुण्ड्रचापके करपङ्कजः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रीनिपाशपाणये उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अंचत पंचशिखोच्चमञ्च निकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं
गौरीं कुलालापिनीं माला पुष्पसृणी गुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरां लीलासमुद्रां भजे। चिन्तामणिग्रहवराञ्चितशक्तिचक्रां रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमस्वं सुखमारूढवती सुवर्णवर्णां विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोव्यात् अरुणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हीन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदाने अनुरक्तकरां नवेन्दुचूडां अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीति करं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवलकलं गुरुकृपारसं लोचने जपास हृदयं रुचौ जपवटाभिरामं करे जटा निविडितं कचे जयति जीवितं शाम्भवं दत्तात्रेयं शिवं शान्तम् इन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवम् अवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुरबाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वं गुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्रीनिपाशपुष्पशरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रीनिपाशपाणये उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अंचत पंचशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं माला पुष्पसृणी गुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरां लीलासमुद्रां भजे। चिन्तामणिग्रहवराञ्चितशक्तिचक्रां रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमस्वं सुखमारूढवती सुवर्णवर्णां विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं
करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्ष्यपक्षको व्यात् अरुणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हीन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानेः अनुरक्तकरां नवेन्दुचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीति करं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवलकलं गुरुकृपारसं लोचने जपास हृदयं रुचौ जपवटाभिरामं करे जटा निविडितं कचे जयति जीवितं शाम्भवं दत्तात्रेयं शिवं शान्तम् इन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवम् अवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुम् चतुरबाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वं गुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात् श्रीनिपाशपुष्पशरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिताविभूषितनिजाङ्गमूर्तये ललितेषु चापश्रीनिपाशपाणये उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः अंचत पंचशिखोच्चमञ्च निकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं मालापुष्पश्रेणी गुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्रं रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमस्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्ष्यपक्षको व्यात् अरुणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हीन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानेः
प्रदानेः अनुरक्तकरां नवेन्दुचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीति करं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवलकलं गुरुकृपारसं लोचने जपास हृदयं रुचौ जपवटाभिरामं करे जटा निविडितं कचे जयति जीवितं शाम्भवं दत्तात्रेयं शिवं शान्तं इन्द्रनीलनिभं प्रभुं आत्ममायारतं देवं अवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुरबाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वं गुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्रीनिपाशपुष्पशरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिताविभूषितनिजाङ्गमूर्तये ललितेषु चापश्रीनिपाशपाणये उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अंचत पंचशिखोच्चमञ्च निकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं मालापुष्पश्रेणी गुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्रं रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमस्वं सुखमारूढवती सुवर्णवर्णां विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोव्यात् अरुणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हीन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानेः अनुरक्तकरां नवेन्दुचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीति करं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवलकलं गुरुकृपारसं लोचने जपास हृदयं रुचौ जपवटाभिरामं करे जटा निविडितं कचे जयति जीवितं शाम्भवं दत्तात्रेयं शिवं शान्तं इन्द्रनीलनिभं प्रभुं आत्ममायारतं देवं
अवधूतं दिगंबरं भस्मोद्धूलित सर्वांगं जटाजूटधरं विभुं चतुरबाहुमुदारांगं प्रफुल्ल कमलेक्षणं ज्ञानयोगनिधिं विश्वं गुरुं योगिजनप्रियं भक्तानुकंपिनं सर्व साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्रीनिपाशपुष्पशरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिता विभूषित निजांगमूर्तये ललितेषु चापश्रीनिपाशपाणये उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अंचत पंचशिखोच्चमञ्च निकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं माला पुष्पश्रेणी गुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्रां रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमस्वं सुखमारूढवती सुवर्णवर्णां विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोव्यात् अरुणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हीन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानेः अनुरक्तकरां नवेन्दुचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीति करं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवलकलं गुरुकृपारसं लोचने जपास हृदयं रुचौ जपवटाभिरामं करे जटा निविडितं कचे जयति जीवितं शाम्भवं दत्तात्रेयं शिवं शान्तम् इन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवम् अवधूतं दिगंबरं भस्मोद्धूलित सर्वांगं जटाजूटधरं विभुं चतुरबाहुमुदारांगं प्रफुल्ल कमलेक्षणं ज्ञानयोगनिधिं विश्वं गुरुं योगिजनप्रियं भक्तानुकंपिनं सर्व साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्रीनिपाशपुष्पशरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां
ललितां भजे ललितचन्द्रचूलिकां ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणये उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अंचत पंचशिखोच्चमञ्च निकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं माला पुष्पसृणी गुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे। चिन्तामणिग्रहवराञ्चितशक्तिचक्रां रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमस्वं सुखमारूढवती सुवर्णवर्णां विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोव्याद् अरुणाभः परमेश्वरी सहायः। रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः। अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानेः अनुरक्तकरां नवेन्दुचूडाम् अखिलेशीं भुवनेश्वरीं भजामः। बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीति करं शम्भुं समाश्रये। कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवलकलं गुरुकृपारसं लोचने जपास हृदयं रुचौ जपवटाभिरामं करे जटा निविडितं कचे जयति जीवितं शाम्भवं दत्तात्रेयं शिवं शान्तं इन्द्रनीलनिभं प्रभुं आत्ममायारतं देवं अवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुरबाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वं गुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्रीनिपाशपुष्पशरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणये उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अंचत पंचशिखोच्चमञ्च निकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं माला पुष्पसृणी गुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे। चिन्तामणिग्रहवराञ्चितशक्तिचक्रां
रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमस्वं सुखमारूढवती सुवर्णवर्णां विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोव्यात् अरुणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानेः अनुरक्तकरां नवेन्दुचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीति करं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवलकलं गुरुकृपारसं लोचने जपास हृदयं रुचौ जपवटाभिरामं करे जटा निविडितं कचे जयति जीवितं शाम्भवं दत्तात्रेयं शिवं शान्तं इन्द्रनीलनिभं प्रभुं आत्ममायारतं देवं अवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुरबाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वं गुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात् श्रीनिपाशपुष्पशरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिताविभूषितनिजाङ्गमूर्तये ललितेषु चापश्रीनिपाशपाणये उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः अंचत पंचशिखोच्चमञ्च निकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं मालापुष्पश्रेणी गुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्रां रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमस्वं सुखमारूढवती सुवर्णवर्णां विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोव्यात् अरुणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां
नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हीन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानेः अनुरक्तकरां नवेन्दुचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीति करं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवलकलं गुरुकृपारसं लोचने जपास हृदयं रुचौ जपवटाभिरामं करे जटा निविडितं कचे जयति जीवितं शाम्भवं दत्तात्रेयं शिवं शान्तं इन्द्रनीलनिभं प्रभुं आत्ममायारतं देवं अवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुरबाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वं गुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात् श्रीनिपाशपुष्पशरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रीनिपाशपाणये उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः अंचत पंचशिखोच्चमञ्च निकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं मालापुष्पश्रेणी गुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्रं रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमस्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोव्यात् अरुणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हीन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानेः अनुरक्तकरां नवेन्दुचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीति
करं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवलकलं गुरुकृपारसं लोचने जपास हृदयं रुचौ जपवटाभिरामं करे जटा निविडितं कचे जयति जीवितं शाम्भवं दत्तात्रेयं शिवं शान्तम् इन्द्रनीलनिभं प्रभुं आत्ममायारतं देवम् अवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुरबाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वं गुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्रीनिपाशपुष्पशरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रीनिपाशपाणये उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अंचत पंचशिखोच्चमञ्च निकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं मालापुष्पश्रेणी गुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्रं रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमस्वं सुखमारूढवती सुवर्णवर्णां विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोव्यात् अरुणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिताहीन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानेः अनुरक्तकरां नवेन्दुचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीति करं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवलकलं गुरुकृपारसं लोचने जपास हृदयं रुचौ जपवटाभिरामं करे जटा निविडितं कचे जयति जीवितं शाम्भवं दत्तात्रेयं शिवं शान्तम् इन्द्रनीलनिभं प्रभुं आत्ममायारतं देवम् अवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुरबाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वं गुरुं योगिजनप्रियं
ભક્તાનુકંપિનમ સર્વ સાક્ષિણમ સિદ્ધ સેવિતમ એવં યહ સતતમ ધ્યાયેત દેવદેવમ સનાતનમ સમુક્તઃ સર્વ પાપેભ્યો નિઃશ્રેયસમવાપ્નુયાત.